एतादृश सभायाः पूर्णता सम्पादनीया इत्येव किञ्चित् दृष्टं 15 निमेषः पूर्वमेव दृष्टं एकेनैव वाक्यार्थेन सभायाः पूर्णता न भवति इति कृत्वा अस्माभिः द्वयमपि किञ्चित् वक्तव्यम् इति समीचीनम् अग्रजेन एवमपि अत्र अहमपि किञ्चित् प्रयत्नं करोमि। अधुना सौन्दर्यलहरी इति भगवत्पादेन अत्र लिखितं। नाम अत्र मन्त्रशास्त्रम् इति वक्तुं शक्यते वा अथवा तन्त्रशास्त्रम् इति वक्तुं शक्यते वा अथवा काव्यो इति वक्तुं शक्यते वा इति। अत्र तादृश ग्रन्थे प्रथमश्लोकमेव स्वीकृत्य शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुम् अपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथम् अकृतपुण्यः प्रभवसि इति स्वीकृत्य किञ्चिदिव वदामि। अत्र हे भगवती शिवः देवः शक्त्या युक्तो भवति चेत् शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं तस्मात् शक्तः प्रभवितुं समर्थः भवति। शक्तः शिवः देवः सः प्रभवितुं समर्थः भवति। न चेद् एवं देवो न खलु कुशलः स्पन्दितुम् अपि। न खलु नाम न्यायते एव खलु इति एवं रीत्या अत्र न खलु कुशलः प्रसिद्धार्थकं तत्र न खलु कुशलः स्पन्दितुमपि शिवः स्पन्दितुमपि कुशलः न भवति इति स्पन्दनमपि सम्पादयितुं न शक्नोति इति तत्र अर्थः। तस्मात् हरिहर विरिञ्चादिभिः अत्र नाम अत्र ब्रह्म विष्णु महेश्वरादिभिः अत्र हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथम् अकृतपुण्यः प्रभवति इति। पुण्यं विना कथं अत्र प्रणन्तुं वा स्तोतुं वा कथं शक्नुवन्ति इत्यर्थः। अत्र शिवशब्देन सर्वमङ्गलोपेतः सदाशिवतत्त्वम् इति उच्यते। अत्र वशुकान्तौ इति धातुः अत्र वशुकान्तौ इति धातुः तत्र वश इति वदति तत्र शिव इति अभवत्। यथा पश्यकः कश्यपः इति अभवत् यथा हिस् धातुः हिसि धातोः हिंस शब्दः तेन सिंहः इति यथा अभवत् एवम् अत्र वशु धातुः अत्र शिवः इति अभवत् इति। एवं तत्र अर्थत्रयं प्रतिपादितम् अत्र। नाम अत्र प्रथमतः वशति प्रकाशते अत्र स्वयं प्रकाशः इति एकः अर्थः। वशति इति वशति प्रकाशते इति वश इति प्रकाश कान्तौ चित्तं खलु कान्तिः इच्छा इति व्याख्यातं कौव्यः लटि किं रूपं भवति वष्टि इति भवति तदेव मया वष्टि इति वा वसति इति कथम् उच्यते अदादिः किल वष्टि भावुरि वष्टि इति अस्ति किल प्रकाशते इत्येव अर्थः। भवती वसति कुत्रापि तत्र भाष्ये दृष्टं किञ्चित् दोषः अस्ति। मास्तु चिन्तने मम दर्शने दोषः भवति तत्र भाष्ये दोषः मास्तु मम दर्शने दोषः अस्ति इत्येव प्रयोगः कथम् इत्येव द्रष्टव्यम्। तदनन्तरं स्वस्मिन् प्रपञ्चं प्रकाशयति इति द्वितीयः अर्थः। तदनन्तरं शीङ् स्वप्ने इति धातुः अत्र स्वप्नः नाम तत्र अविद्या तासा अविद्यायाः नाशकः स्वप्नम अविद्या वाति
वाति इति नाशयति इत्यर्थः। स्वप्नम् अविद्या वाति नाशयति इति शिवः इति तृतीयः। तत्र एवम् इतः पूर्वम् उक्तरीत्या शिवः जगन्निर्माणशक्त्या युक्तः, यथा अविद्यावच्छिन्नचैतन्यं ब्रह्म, एवम् अत्र जगन्निर्मातशक्त्या युक्तः विद्याविच्छिन्नं ब्रह्म अविद्यावच्छिन्नं ब्रह्म इति। अविद्योपहितं ब्रह्म अविद्योपहितं ब्रह्म इति वा, तेन शक्त्या युक्तः भवति। यथा शक्त्या युक्तः प्रपञ्चं निर्मातुं शक्तः भवति इति। न चेदेवं देवो ततः स्पन्दितुमपि न शक्नोति इति। अधुना आगमार्थः उच्यते। अत्र आगमार्थः नाम अत्र शिवशब्देन नवयोनिचक्रात्मक नाम श्रीचक्रस्य नवयोनिचक्रः इत्यपि नामः अस्ति। अत्र चक्रात्मक श्रीचक्रमध्ये चतुर्योन्यात्मकम् अर्धचक्रं शिवचक्रं। तदनन्तरं शक्तिशब्देन पंचयोन्यात्मकम् अर्धचक्रम् उच्यते। नवयोन्यात्मक श्रीचक्रे शक्तिर्नाम पंचयोन्यात्मकम् अर्धचक्रम् उच्यते। तादृश ये अर्थद्वय मेलनेन नवयोन्यात्मकं श्रीचक्रं भवति। तेन एव तस्मात् चक्रात् एव जगत् उत्पत्ति स्थिति लया च भवति। यदि केवलम् अर्धचक्रमेव अस्ति चेत् जगत् उत्पत्ति स्थिति लया न भवति। उभयोः मेलने एव अत्र उत्पत्ति स्थिति लया भविष्यति इति। एवं श्रीचक्रात्मकरूपेण अपि एतादृशश्लोकस्य अर्थं विवृतुं शक्यते इति उक्त्वा विरमामि। धन्यवादः भोः। मया केवलं भाषार्थं शिवशक्त्या युक्तो यदि भवति शब्दः भवति। शक्त्या नाम शुगर् शिवः काफी शक्त्या युक्तश्चेदेव न भवितुं शक्नोति। तद्विना नास्ति चेत् पातुं न शक्यते। केनचित् प्रभाव्याख्यानं शक्त्या युक्तः